पूर्वम् एकं स्तुतिं वदामि। ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। सर्वेषां स्वागतम्। अस्तु, अस्माकं गतकक्षायां के बिन्दवः अस्माभिः स्पृष्टाः इति किञ्चित् स्मरामः। तर्हि रमेशः रोटिकाम् अन्नं च खादति। तर्हि च इत्यस्य प्रयोगः। सुरेशः उज्जयिनीं काशीं च गच्छति। एतादृशं चकारस्य प्रयोगः आसीत्। अनन्तरम् एव इत्यस्य प्रयोगः। सिंहः वने एव वसति। सिंहः कुत्र वसति? सिंहः वने एव वसति। समीचीनं। हाँ, मीनः कुत्र वसति? मीनः जले एव वसति। समीचीनं। मीनः जले एव वसति, अतः समुद्रे एव वसति। शिशुः रोटिकां न खादति, दोसां न खादति। किं खादति? किं पिबति? दुग्धमेव पिबति। शिशुः दुग्धमेव पिबति। एवं एवकारस्य प्रयोगः। एव इत्यस्य अर्थं वयं ज्ञातवन्तः। अनन्तरं क्षीरमेव पिबति। अनन्तरं अतः, अतः इति प्रयोगः आसीत् खलु। ज्वरः अस्ति, अतः विद्यालयं न गच्छामि। गृहे पूजा अस्ति, अतः मालां करोमि, अतः रंगवल्लीं करोमि। मम पिपासा अस्ति, अतः जलं पिबामि। वृष्टिः अस्ति, अतः छत्रं स्वीकरोमि। स्वीकरोति, एषा बालिका स्वीकरोति। समीचीनं। शैत्यमस्ति, अतः स्वेदकं स्वीकरोति। शैत्यमस्ति, अतः स्वेदकं स्वीकरोति। छत्रम, अम्ब्रेला इन संस्कृत छत्रम, छत्रम। समीचीनम्। अस्तु। एवं यदि वृष्टिः अस्ति तर्हि किं भवति? छत्रं स्वीकरोति। यदि वृष्टिः अस्ति तर्हि छत्रं स्वीकरोति। यदि शैत्यमस्ति तर्हि अग्निं ज्वालयति, तर्हि स्वेदकं स्वीकरोति। समीचीनम्। यदि जिज्ञासा अस्ति तर्हि पठामि। समीचीनम्। एवं यदि तर्हि। अनन्तरम् अहं गायकः अस्मि। अहं गायकः अस्मि। भवान् कः अस्ति? वेंकट महोदय। अहं शिक्षकः अस्मि। न, अहं शिक्षकः अस्मि। एवं समीचीनं, समीचीनं। अहं गायकः अस्मि, अहम् आचार्यः अस्मि, अहम् अध्यक्षः अस्मि, अहम् अधिवक्ता अस्मि, अहं सैनिकः अस्मि, अहं छात्रः अस्मि। एवं अस्मि इत्यस्य प्रयोगः भवति। यदा प्रश्नः भवति कथं? पूर्वमपि पठितम्, एतत् पुनः स्मारणम्। अहं गायकः अस्मि, भवान् कः अस्ति इति प्रश्नः। भवान् कः अस्ति इति प्रश्नः। समीचीनम्। एवमेव स्त्रीलिंगे किं भवति? एवमेव स्त्रीलिंगे भवति अहं गायिका अस्मि, भवती का अस्ति? अहं नायिका अस्मि, भवती का अस्ति? अहम् अधिवक्त्री अस्मि, भवती का अस्ति? एवं प्रश्नः भवति। चित्रं दर्शयति वा प्रकाश महोदय? पुस्तकयोः चित्रम्। एतावत् पुनः स्मारणम्। अत्र पुस्तके वस्तुतः न वक्तव्यम्। चित्रं स्थिरं भवेत्।
यदि तर्हि तिष्ठतु तिष्ठतु अत्र पश्यतु सम्भाषणसन्देशः इति संस्कृतभारतीतः प्रकाशनं भवति। एषा पत्रिका अस्ति, एषा पत्रिका मासिकी पत्रिका अस्ति। सन्देशः सम्भाषणसन्देशः एतत् संस्कृतभारती पक्षतः एतस्याः प्रकाशनं भवति। अनेके विश्वे जनाः एतस्याः पत्रिकायाः आनन्दं स्वीकुर्वन्ति। नूतनलेखानाम् अत्र प्रकाशनं भवति। नूतनलेखाः ये भवन्ति, इदानीं कश्चन नूतनं कथां लिखति, अत्र प्रकाशितं भवति। गीतं लिखति, अत्र प्रकाशितं भवति। हास्यकणिका भवति, अत्र प्रकाशितं भवति। एवं सम्भाषणसन्देशे एतेषां प्रकाशनं भवति। मासिकी पत्रिका एषा अस्ति। अनन्तरं पुस्तकमस्ति प्राइड ऑफ इंडिया, ए ग्लिम्स इन्टु इंडियन साइंटिफिक हेरिटेज। सम्यक् एतत् अत्यन्तं महत्वपूर्णं पुस्तकमस्ति प्राइड ऑफ इंडिया। एतत् अत्र भारतस्य प्राचीन विज्ञानं संस्कृत कोट दत्वा, इत्युक्ते संस्कृते कुत्र तत् अस्ति तत् दत्वा तस्य विषये सम्यक् वर्णनम् अस्ति। इदानीं रश्मि इत्युक्ते लाइट स्पीड, अनन्तरं किम् उच्यते सर्जरी, अनन्तरं प्लांट ग्राफ्टिंग, एतादृशं बहवः विषयाः, एस्ट्रोलॉजी, एवं सर्वं बहवः विषयाः अत्र सन्ति। एतत् फ्लिपकार्ट अमेज़न मध्ये अपि लभ्यते। प्रायः 3,500 रूप्यकाणि, 3,500 रुपीस् एतस्य मूल्यं भवति। भवन्तः स्वीकर्तुं शक्नुवन्ति। ये साइंस, क्षम्यतां, ये साइंस जनाः सन्ति ते सम्यक्, तेषां कृते लाभदायकं भवति। भवन्तः एतत् स्वीकर्तुम् अर्हन्ति। अस्तु, प्राइड ऑफ इंडिया सम्भाषणसन्देशः। अग्रे गच्छामः। पश्यतु, द्रोणाचार्यः अस्ति गुरुः, अर्जुनः अस्ति शिष्यः। द्रोणाचार्यः गुरुः अस्ति, अर्जुनः शिष्यः अस्ति। तर्हि यथा गुरुः भवति तथा शिष्यः भवति। अर्जुनः अपि महावीरः अस्ति, द्रोणः अपि शस्त्रविद्यायां महान् तत्र आसीत्। तर्हि यथा गुरुः तथा शिष्यः, यथा गुरुः भवति तथा शिष्यः भवति। यथा शिक्षकः भवति तथा छात्रः भवति। यथा शिक्षकः भवति तथा छात्रः भवति। यथा जननी भवति, जननी अस्ति तथा पुत्री अस्ति। यथा जननी तथा पुत्री अस्ति। समीचीनम्। एवं यथा यथा तथा मीनिंग किमस्ति? उदाहरणं पश्यतु। अरिजित् अस्ति, जानाति वा? सिंगर अस्ति। हरि ओम्। रेस्पान्स् नास्ति। वदतु महोदय। प्रलय महोदय ध्वनि। प्रलय महोदय ध्वनि न गच्छति। ध्वनि नास्ति। ध्वनि नास्ति, सॉरी। महोदय श्रवणं भवति वा? अत्र आम् आगतम्। आम्। श्रवणं भवति वा? अस्तु, श्रूयते, वदतु। श्रूयते। यथा वृक्षः अस्ति तथा फलानि सन्ति। यथा वृक्षः अस्ति तथा फलानि सन्ति। आम्, सम्यक् अस्ति। यथा कर्म तथा फलम्। यथा कर्म तथा फलम्। समीचीनम्। एवं विराटः
यदा कनेक्षन् आगच्छति चित्रं गच्छति आगच्छति तदा चित्रं गच्छति चित्रं न चित्रं गच्छति न यदा तदा एतद् यथा तथा नास्ति यथा वृक्षः तथा फलं यथा वृक्षाः तथा फलानि सन्ति एवं यथा विराटः क्रीडति तथा हार्दिकः न क्रीडति यथा विराटः क्रीडति तथा हार्दिकः न क्रीडति आशा भोसले यथा गीतं गायति तथा हिमेशः गीतं न गायति तथा हिमेशः गीतं गायति वा न गायति न गायति न गायति लता न गायति वा ओ स्यात् अहं न जानामि गीतविषये तथा ज्ञानं नास्ति नरेन्द्रः यथा वदति तथा करोति एषः कः नरेन्द्रः भवन्तः जानन्तु नरेन्द्रः विवेकानन्दः अपि अस्ति भवतां ज्ञानं तत्र भवेत् यथा तथा एवं प्रकाश महोदय हरि ओम प्रकाश महोदय श्रवणं एकम् उदाहरणं वदतु यथा तथा स्वीकृत्य आम् अहं दर्शयामि एकं पश्यन्ति वा अत्र सर्वं दृश्यते पश्यन्तु यथा एतद् उपहारम् अस्ति तथा एतद् उपहारं नास्ति नास्ति समीचीनं यथा एतद् उपहारं तथा एतद् उपहारं नास्ति पश्यतु यथा पाणिनीय धातु पाठ पुस्तकम् अस्ति तथा गेय गीत मंजरी नास्ति यथा तथा पश्यतु यथा स्थूला अस्ति तथा स्थूला नास्ति यथा अंडरटेकर बलिष्ठः अस्ति तथा अहं बलिष्ठः नास्मि समीचीनं यथा इदानीम् अन्ये वदिष्यन्ति यथा माउंट एवरेस्ट उन्नतः अस्ति तथा विंध्य पर्वतः उन्नतः नास्ति उत्तमं यदा पुष्पाणि सन्ति तदा मधुमक्ख्यः सन्ति यथा पुष्पाणि सन्ति न एतत् सम्यक् नास्ति महोदय यथा तथा अहं पुनः एकं दर्शयामि यथा पश्यतु एवरेस्ट् यथा उन्नतः अस्ति K2 तथा उन्नतः नास्ति किंचित लघु अस्ति यथा तथा जैसा वैसा पश्यतु यथा दन्तकान्ति टूथपेस्ट अस्ति यथा दन्तकान्ति अस्ति तथा दन्तः नास्ति नास्ति समीचीनं यथा मम दन्तकूर्चः अस्ति तथा प्रलयस्य दन्तकूर्चः नास्ति मम नास्ति इदानीम् अन्ये उदाहरणानि वदन्ति कमरे का भी खुल रहा होगा नहीं कमरे का आपके कमरे का सारे खोल रखे आपने अरे महोदय सारे खोल रखे एतत् पिधानं करोतु एतत् न श्रोतव्यं ये अस्माभिः न श्रोतव्यं म्यूट् कृत्वा गुरुजी हाँ जी एक उदाहरण कर सकते हैं रमेश उन्नता अस्ति दिनेश उन्नत न अस्ति तर्हि यथा रमेशः उन्नतः अस्ति तथा दिनेशः नास्ति इसी से यथा तथा सर तथा है कि तदा है तदा तदा तथा तथा था है कि दा है यथा तथा थ है थ सेकंड ठीक है और उसके बाद विसर्ग है ना विसर्ग नास्ति सर अगर स्क्रीन पे सर अगर स्क्रीन पे मीनिंग जैसा थैंक यू सर
अगर स्क्रीन पे लिखा हुआ आ जाए तो थोड़ा सा लिखने में आसानी हो जाएगी। यथा तथा विसर्ग है या नहीं है क्लियर हो जाएगा। चैट् पश्यतु कृपया सर्वे चैट् पश्यन्तु चैट् चैट् मध्ये अस्ति चैट् मध्ये लिखति सः पश्यतु चैट् मध्ये अस्ति पश्यतु पश्यतु हाँ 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 अंकुर द्विवेदी जी उदाहरणं वदति वा सर एक बार हिंदी में यथा और तथा का मीनिंग बता दिए एक बार। यदा देवता अस्ति ये तो ऐसा तदा आदत है। दुर्देवता नास्ति। हाँ यदा ओ, देवता उत्तमम्। अस्ति तदा यथा दुर्देवता देवता नास्ति। अस्ति तथा दुर्देवता नास्ति। दुर्देवता यथा नास्ति। देवः अस्ति तथा दैत्यः नास्ति। यथा हाँ, अर्जुनः समीचीनं। धनुर्धरः तथा भीमः धनुर्धरः नास्ति। यथा नास्ति। भीमः गदाधरः तथा तथा अर्जुनः अर्जुनः गदाधरः गदाधरः नास्ति। हाँ, उत्तमम्। यथा हिमालय पर्वत रमणीयम् अस्ति रमणीयः अस्ति। हाँ, रमणीय अस्ति तथा विन्ध्याचल पर्वत रमणीय न अस्ति। रमणीयः नास्ति। समीचीनं। हाँ, हाँ, कश्चित् अन्यः उदाहरणं वदति वा? कोई और एक उदाहरण बताएंगे? यदा यथा क्षमताशाली नरेंद्र मोदी अस्ति तथा राहुल गांधी नास्ति। तथा राहुल गांधी नास्ति। यथा बलवान् अस्ति नरेन्द्रः तथा बलवान् नास्ति राहुलः। अस्तु अस्तु अस्तु। यथा प्रद्योतः अत्र रेखांकनं करोति तथा अन्यः कोऽपि न करोति। प्रद्योतः एव करोति वा? अस्तु अस्तु सः गृहीतवान्। यथा तथा इति प्रयोगः जैसा वैसा इति शब्दः अस्ति। माने जैसा वैसा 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 फल कर्म तथा फलम जैसा काम वैसा फल। यथा सृष्टिः तथा किं यथा दृष्टिः तथा सृष्टिः यथा राजा तथा जनकः। बहु सम्यक् यथा राजा तथा प्रजा। अस्तु कृपया चैट मध्ये पश्यन्तु स्वयमपि वाक्यं तत्र लिखन्तु। यथा मति तथा गति। आम् सम्यक् अस्ति। यथा मति तथा गति। ओ उत्तमं बहु समीचीनं। यदा आरक्षकः अस्ति तदा चोरकः नास्ति। आम् सत्यम्। यथा युवराजः सुन्दरः भवति तथा सामान्यः मानवः न भवति। वक्तुं शक्यते वा? सामान्यः युवराजः अस्ति यतः। वाणी गुप्ता जी बहु सम्यक् उदाहरणं लिखति। यथा संस्कृत भारती अध्यापनं करोति तथा अन्यः न करोति इति तस्य लेखनं तस्याः। समीचीनं धन्यवादः। अग्रे गच्छतु अग्रे गच्छतु। यथा वृक्षः तथा फलं। समीचीनम्। आम्रफलं। यथा आम्रवृक्षः। आम्रफलं। आम्रफलं सत्यम्। अग्रे नयतु। रमेशः पश्यन्तु अत्र रमेशः 5 वादने उत्तिष्ठति। रमेशः कदा उत्तिष्ठति? 5 वादने उत्तिष्ठति। रमेशः 5 वादने उत्तिष्ठति। रमेशः 5:30 6:30 रमेशः 5:30 6:30 योगासनं करोति। श्रूयते? श्रूयतु। किन्तु स्क्रीन् न गच्छति प्रकाश महोदयस्य।
श्रूयामि अस्तु अस्तु तर्हि रमेशः सार्धपञ्चवादनतः सार्धषड्वादनपर्यन्तं योगासनं करोति। तर्हि तः पर्यन्तं से तक 5:30 बजे से 6:30 बजे तक। तर्हि सार्धषड्वादनतः सप्तवादनपर्यन्तं रमेशः ध्यानं करोति। रमेशः ध्यानं करोति। रमेशः सप्तवादनतः सपादसप्तवादनपर्यन्तं स्नानं करोति। स्नानं करोति। तर्हि सप्तवादनपर्यन्तं स्नानं करोति। अनन्तरं रमेशः सार्धसप्तवादनतः 8वादनपर्यन्तं पूजां करोति। सर ये सार्थ क्यों लगा रहे हैं आप? पूजा रमेशः कदा पूजां करोति? रमेशः सार्धवादनतः 8वादनपर्यन्तं पूजा करोति। तः 8वादनपर्यन्तं पूजां करोति। रमेशः 8वादनतः सार्ध 8वादनपर्यन्तं पत्रिकां पठति। रमेशः अग्रे प्रकाश महोदय रमेशः सार्ध 8वादनतः 9वादनपर्यन्तम् अल्पाहारं करोति। सार्ध 8वादनतः 9वादनपर्यन्तम् अल्पाहारं करोति। सार्ध 9वादने रमेशः कार्यालयं गच्छति। सार्ध 10वादने रमेशः चायं पिबति। सार्ध 10वादनतः सार्ध 5वादनपर्यन्तं कार्यं करोति। रमेशः 1वादनतः सार्ध 1वादनपर्यन्तं भोजनं करोति। रमेशः 1वादनतः सार्ध 1वादनपर्यन्तं भोजनं करोति। सम्यक् अस्ति? अहं प्रातः सार्ध 5वादनतः सार्ध 6वादनपर्यन्तं योगासनं करोमि। अहं प्रातः सार्ध 7वादनतः 8वादनपर्यन्तं वेदं पठामि। वेदं पठामि। समीचीनम्। अधुना कः कदा कदा किं करोति वक्तव्यम्। अहं प्रश्नं करोमि। लक्ष्मीन् कः? सार्ध पंच रमेशः कः अस्ति? रमेशः सार्ध 5वादनतः सार्ध 8वादनं पर्यन्तं योगासनं करोति। सार्ध 6वादनपर्यन्तं सार्ध 6वादनपर्यन्तं योगासनं करोति। कश्चित् अन्यः वदतु। कोई और एक बताएं। स्वयं वदतु। हरि ओम। 7:30 बजे से 8 बजे तक सार्ध 7वादनतः 8वादनपर्यन्तं रमेशः पूजां करोति। 7वादनतः वदतु वदतु वदतु। अहं वदतु। सार्ध 7वादनतः 8वादन
वादनं पर्यन्तं वाद रिवाज को क्या बोलते हैं? अभ्यासम, संगीताभ्यासम। करोति करोमि करोमि। अभ्यासं करोमि। पश्यतु, एवं न वक्तव्यं सप्तवादनं तः सपाद सप्तवादनं पर्यन्तं सम्यक् नास्ति। सप्तवादनतः सपाद सप्तवादन पर्यन्तम् एवं वक्तव्यं। सम्यक् अस्ति? हाँ हाँ, कोई और उदाहरणं वदतु, उदाहरणं वदतु कश्चित् अन्यः। प्रयत्नं मीनिंग कोशिश करना, ट्राइंग। हाँ, कोशिश करना। उदाहरणं वदति वा कृपया? आनंद महोदय। वदतु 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 वदतु। नहीं, कश्चित् अन्यः वदति। पृच्छामि। वदतु वदतु महोदय। रमेशः सार्ध षट् वादने वादनतः सप्त पर्यन्त ध्यानं करोति। सप्तवादन पर्यन्तं पर्यन्तं ध्यानं करोति। किं करोति? ध्यानं करोति। सार्धषड्वादनतः तक, 6:30 बजे से 7 बजे तक। गुरुजी, टू गुरुजी, हाँ गुरुजी, हाँ जी, अहम, हाँ गुरुजी वदतु, अहं वदामि। पादोन षड्वादनं तः सप्तवादनं पर्यन्तं स्नानं करोमि। सम्यक अस्ति। सर ये एक चीज क्लियर नहीं हो रही है। 6:30 से लेके 7 o'clock, मतलब 6:30 to 7 o'clock के लिए क्या हमने 60 यूज किया? पर्यंतम का मतलब होता है तक। क्या लगाएंगे? लिमिट। आप जैसे उदाहरण हेतु हम कानपुर तः दिल्ली पर्यंतम गच्छामि। अब दिल्ली के आगे जाना है कि नहीं अभी पता नहीं। अभी दिल्ली पर्यंतम गच्छामि, हमारी जो फ्लाइट अस्ति वो कानपुर से दिल्ली पर्यंतम, बस। और दिल्ली तः, जैसे कोई राजधानी एक्सप्रेस है, वो नई दिल्ली तः डिब्रूगढ़ पर्यंतम गच्छति, या नई दिल्ली तः हावड़ा पर्यंतम गच्छति। अब हावड़ा के आगे तो समुद्र है, तो नहीं जा सकते ना। तो तह लग रहा है इसमें, तह नहीं, कहाँ माने दिल्ली तह, जहां से प्रारंभ वहां से तह, और जहां पे समाप्त वहां पर्यंतम। पर्यंतम। तो यहाँ पे हमें 60 के साथ तह लगाना है 6:30 से पहले। हाँ, जैसे उदाहरण हेतु भारतस्य सीमा अरुणाचल तः और गुजरात पर्यंतम अस्ति। तो अरुणाचल तः वहां से प्रारंभ ना, तो तः, और कहाँ तक? तो गुजरात पर्यंतम अस्ति, या कन्याकुमारी तः काश्मीर पर्यंतम अस्ति, ऐसे बोल सकते। काश्मीरम पर्यंतम। थैंक यू सर, थैंक यू सर। हाँ, काश्मीर पर्यंतम। हाँ, काश्मीरम पर्यंतम। हाँ, काश्मीरम पर्यंतम न, तत्र काश्मीर पर्यंतम इति एकम योज्य, तत्रैव योज्य। हाँ, माने एक साथ काश्मीर पर्यंतम। तो अब वाक्य कुछ हम सबको बोलने हैं। वैसे हम उदाहरण हेतु कुछ हम रेलगाड़ियों का उदाहरण ले सकते हैं। जैसे नई दिल्ली तः बेंगलुरु पर्यंतम कर्नाटका एक्सप्रेस। हाँ, तो नई दिल्ली तः बेंगलुरु पर्यंतम कर्नाटका एक्सप्रेस यानम गच्छति। तो ऐसे पर्यंतम। इसी प्रकार अहम प्रातः काले 5:30 सार्धषड्वादन पर्यंतम
योगासनम करोमि, ध्यानम करोमि, पूजनम करोमि, ये अपने मन से कर सकते हैं। तो सार्ध पंचवादनतः सार्ध षड्वादन पर्यंतम, ये प्रयोग। हाँ, ऐसे सार्ध षड्वादनतः पर्यंतम किम करोमि, आप लोग बोलिए किम करोमि, सर्वे वदन्तु। शयनं करोमि इति वदतु। ऐटि मध्ये जागरणं भवति। अहं सार्ध अष्टवादनतः नववादनपर्यन्तं खादामि। अल्पाहारः, सम्यक्, सत्यं सत्यं, सम्यक्, उत्तमम्। अन्ये अपि वदन्तु कृपया, बोलने से आता है। बोलिए। अहं सार्ध अष्टवादने तः कार्यालयं गच्छामि। आम, सार्ध पंचवादने। हाँ, यदि हमको केवल एक क्रिया करनी ना, तो सार्ध पंचवादने कार्यालयं गच्छामि, किंतु सार्ध पंचवादनतः या प्रातः 10 वादनतः सायं 5 वादन पर्यंतम कार्यालयं गच्छामि, माने एक लिमिट हो गई। प्रातः 10 वादनतः सायं 5 वादन पर्यंतम। जैसे वैद्य महोदय अस्ति न, अत्र चिकित्सक महोदय अस्ति, तो उनका क्लिनिक का समय भवति कि सायं काले 7 वादनतः 9 वादन पर्यंतम मिलामि, भवति ना। नेत्र रोग विशेषज्ञः, ऐसे हम लोग तः पर्यंतम ऐसे बोल सकते हैं। किमस्ति अत्र? आनंद महोदय किं लिखितवान्? अहम् उज्जैनतः दिल्ली पर्यन्तं गच्छामि। बहु सम्यक्, बहु उत्तमं। प्रलय महोदय आगता वा? आम्, आगतः। वदतु। सम्यक्, इदानीम् एते वदन्ति चेत् सम्यक् भवति, वदन्तु कृपया। अहं सार्ध सप्तवादनतः सायं 8 वादनतः 8 वादनं पर्यन्तं लैब गच्छति। अहं गच्छामि। सम्यक्, साधु। गुरुजी, तत्र गुरुजी, मैं बोलना चाहता हूँ। अहम सार्ध पंच उत्तिष्ठामि, वाद में उत्तिष्ठामि। हाँ, नवीन जी। जी गुरुजी। क्या आपका 2-3 डिवाइसेस है क्या घर में ऑन? हम 5 लोग हैं, पंच प्यारे हैं। आपके नहीं, हम ये कह रहे हैं आपके घर में जैसे इस क्लास को ज्वाइन जो कर रहे हैं वो 2-3 डिवाइसेस से कर रहे हैं क्या? क्योंकि इको हो रहा है। हम अलग अलग कमरे में बैठे हैं, पर कई बार ऐसी ध्वनि प्रॉब्लम समस्या आती है। गुरुजी क्षमा करें। नहीं, ठीक है, बस पूछ रहे हैं हम। हाँ, बस ठीक है। हाँ, मंथन जी वदतु। मंथन महोदय वदतु। अहं सपाद षड्वादनतः सार्ध षड्वादनं पर्यन्तं पूजा करोमि। वादन पर्यंतम नहीं, वादन पर्यंतम। कानपुरं गतवान्, विदेशं गतवान्, विदेशतः, किन्तु पूर्णं वदतु। अत्र तः पर्यन्तम् अहं दिल्लीतः मास्को पर्यन्तं गतवान्, मास्कोतः पेरिस पर्यन्तं गतवान्। अहं न गतवान्, अहं तु सत्यं न वदामि। स्वप्ने गतवान्। गुरुजी, हाँ जी, वदतु। गुरुजी, कोरोना चैना तः पूरा लोकं पर्यन्तं संपूर्ण लोकम
न एवं वदतु कोरोना चैनातः यूरोप पर्यन्तं गतवान् पुनः पर्यन्तम् आगच्छति अमेरिका पर्यन्तं गतवान् पुनः अमेरिकातः गतवान् भारत पर्यन्तं सर्वत्र विसरितं सर्वत्र सर्वत्र अग्रे चलामः गुरुजी यत्र यत्र कोरोना अस्ति तत्र तत्र भयमस्ति उत्तमम् उत्तमम् उत्तमं सम्यक् अस्ति मंथन जी पुनः वक्तुम् इच्छति वदतु गुरुजी बोल सकता हूँ मैं भी वदतु अवश्यम् उज्जैनतः काशीपुर पर्यंत गच्छामि। बहुत सम्यक। हाँ, ये जो हम कहते हैं ना, हम बोल सकते हैं क्या इसको, हम कह सकते हैं अहम वक्तुम इच्छामि या किम अहम वक्तुम शक्नोमि, ऐसा हम लोग बोल सकते हैं। अहम वक्तुम इच्छामि। अहम इच्छामि। राधिका भगिनी वदतु एकक्षण। रायज हैंड कृतवती राधिका भगिनी। यत् रमेशस्य दिनचर्या बहु सम्यक् अस्ति, अहमपि मम जीवने एतादृश दिनचर्यायाः अनुसरणं कर्तुम् इच्छामि। एतत् वाक्यं सम्यक् अस्ति वा? अरे बहु साधु अस्ति, साधु अस्ति, साधु वाक्यं, सम्यक् वाक्यम् अस्ति। हाँ, अग्रे गच्छामः। महोदय अग्रे गच्छामः। हाँ, एतद् अभवत्। हाँ, पश्यतु। आरभ्य अद्य आरभ्य प्रतिदिनं ध्यानं करोमि। अहम् अद्य आरभ्य प्रतिदिनं ध्यानं करोमि। अहम् अद्य आरभ्य किं करोमि? योगासनं करोमि। अहम् अद्य आरभ्य प्रतिदिनं संभाषण संदेशं पठामि। अहम् अद्य आरभ्य प्रतिदिनं वायुविहारं करोमि। अहम् अद्य आरभ्य प्रतिदिनं पूजां करोमि। अद्य आरभ्य इत्युक्ते टुडे ऑनवर्ड्स, आज से लेकर के। सम्यक् अस्ति। अद्य आरभ्य प्रतिदिनं संस्कृते 10 वाक्यानि वदामि। अद्य आरभ्य संस्कृते प्रतिदिनं 10 वाक्यानि वदामि। एवमेव अद्य आरभ्य यथा भवति तथा श्वः आरभ्य भी बोल सकते हैं। जैसे अहम श्वः आरभ्य अल्पाहारं न खादामि। अहम श्वः आरभ्य अल्पाहारं न खादामि। अहम आगामी बुधवासरतः आगामी बुधवासरात् आरभ्य, अथवा तद् न वक्तव्यं, चिन्ता नास्ति। तर्हि अद्य आरभ्य वयं किं किं कुर्मः? अद्य आरभ्य अहं वृक्षारोपणं करोमि। अद्य आरभ्य अहम् अधिकं जलं पिबामि। एवं अद्य आरभ्य इति प्रयोगः भवति। समीचीनम्। सम्यक्। अद्य आरभ्य अहं प्रतिदिनं संस्कृत संभाषणस्य अभ्यासं करोमि। बहु समीचीनं, बहु समीचीनं। हाँ, राधिका अद्य आरभ्य अहं दिनचर्यायाः पालनं करोमि। ओ, बहु समीचीनं। न लिखितवती, न तस्य भावः तस्याः। अस्तु, तस्याः भावः। अहम् अद्य, पश्यन्तु कृपया, अत्र चित्रं दृश्यते। अहम् अद्य लिखामि। अद्य लिखामि। अद्य लिखामि। अद्य आरभ्य रिक्तं कर्गदं नष्टं न करिष्यामि। अद्य आरभ्य पूर्ण कर्गदस्य उपयोगं करिष्यामि। अद्य आरभ्य ये मास्क धरन्ति ते समीचीनाः, नो चेत् ये न धरन्ति ते अद्य आरभ्य एव मास्क धरन्तु, नो चेत् कोरोना आगच्छति। प्रलय महोदयः वदति यत् अद्य आरभ्य कक्षायामपि मास्क धरतु। हाँ, कक्षायामपि मास्क धरतु। नावश्यकम्। नावश्यकम्, एवमेव।
हास्यार्थं वदामः। हा हा महोदय अद्य आरभ्य किं करिष्यन्ति वदतु। हा महोदय अद्य आरभ्य अहं शान्त भविष्यामि। शान्तः भविष्यामि। ओ अधुना भवान् अशान्तः अस्ति। अस्मि। अर्णव महोदय अस्ति वा? कृपया सर्वे संकल्पं वदेयुः। एकमेकं वाक्यम्। अद्य आरभ्य किं संकल्पं स्वीकरिष्यन्ति वदन्तु। अद्य व्रतम् आसीत् बहूनां, गणेश पूजनम् अस्ति न, तो अद्य आरभ्य नूतन संकल्पं स्वीकरोतु। किमपि एकं गुरुजी मैं बोलना चाहता हूँ। अहं वक्तुम् इच्छामि। अद्य आरभ्य प्रतिदिन उद्यानिकी करोमि। आम्, बहु सम्यक्। अद्य आरभ्य नहीं, आरभ्य अद्य आरभ्य अद्य आरभ्य प्रतिदिनं उद्यानिकी करोमि। बागवानी सम्यक् सम्यक् सम्यक्। अहम् अद्य आरभ्य जलं नष्टं न करोमि। बहु सम्यक्। अहम् अद्य आरभ्य प्रतिदिनं संस्कृतं पठामि। समीचीनम्। साधु। अहम् अद्य आरभ्य जलं नष्टं न करोमि। बहु सम्यक्। उत्तमम् उत्तमम्। अहम् अद्य आरभ्य प्रतिदिन योगासनं करोमि। प्रतिदिनं। हाँ राधिका भगिनी वदतु। अहम् आगामी सेमेस्टर आरभ्य पठामि इति अहं सर्वदा परीक्षा पश्चात् विचारं करोमि। हाँ यदि परीक्षायाम् उत्तीर्णः तदा प्रवेशः भविष्यति। मैं बोलना चाहती हूँ। हाँ वदतु। हाँ वदतु। वदतु। अहम् अद्य आरभ्य प्रतिदिन गृह स्वच्छ करोमि। गृह स्वच्छतां करोमि अथवा गृहं स्वच्छं करोमि। चुम्की भगिनी अस्ति किमपि তুমি বলো, আপনি বলুন, তুমি বললে হবে না তো। अद्य आरभ्य अहं प्रतिदिनं संगीत चर्चा करोमि। चर्चां करोमि। हाँ संगीत चर्चां करोमि। समीचीनम्। अहम् अद्य आरभ्य प्रतिदिनं संस्कृते रिवाइज करोमि। सम्यक्। ओ रिवाइज करोति वा? रिवाइज इत्यस्य किं भवति? मिश्रजी वदतु। अनुशीलनं करोमि। अनुशीलनं करोमि इति वदति। अनुशीलनं। हाँ वदतु। आरभ्य प्रतिदिनं योगाभ्यासं करोमि। समीचीनं। हाँ अहं अद्य आरभ्य देवतावन्दनं करोमि। आम् आम् वदतु। इशिका भगिनी वदतु। आम् अहं श्वः आरभ्य प्रतिदिनं प्रातः काले शीघ्रम् उत्तिष्ठामि। उत्तमम् उत्तमम्। श्वः आरभ्य प्रातः काले शीघ्रम् उत्तिष्ठामि। अहम् अद्य आरभ्य क्रीडति। अद्य आरभ्य क्रीडति नहीं, क्रीडामि। क्रीडामि। आरम्भ नहीं, आरभ्य। आरभ्य। जाफरी महोदय वदतु। हम अद्य आरभ्य क्रीडामि। हाँ ठीक ठीक। हाँ मिशाम जाफरी जी वदतु। अहम् अद्य आरभ्य प्रतिदिनं संस्कृत अनुशीलनं करोमि। अनुशीलनं करोमि। हाँ ठीक ठीक समीचीनम्। अंजलि अहं प्रतिदिनं नियमित दिनचर्यायां पालनं करोमि। सम्यक्। सर फूल तोड़ने को क्या बोलेंगे? पुष्पं चिनोमि। पुष्पं चिनोमि। पुष्पं चिनोमि।
हाँ अहम् अद्य आरभ्य फेसबुक बहु समयं न पश्यामि। हाँ समीचीनं समीचीनं। अग्रे चलामः समीचीनं। महोदय। अग्रे चलामः। अग्रे चलामः। चलतु अग्रे चलामः। तर्हि अद्य आरभ्य श्वः आरभ्य पश्यतु, रामायणस्य कथा अस्ति, सर्वे जानन्ति। रामः आञ्जनेयस्य कृते अङ्गुलीयकं ददाति। आञ्जनेयः कुत्र गच्छति? तत्र लङ्कां गच्छति सीतां द्रष्टुं। तदा रामः किं ददाति? अङ्गुलीयकं ददाति। तर्हि रामः आञ्जनेयस्य कृते अङ्गुलीयकं ददाति। माने आंजनेय के लिए, है ना, क्या देता है? अंगूठी देता है। कहा ददाति? रामः। तर्हि रामः आंजनेयस्य कृते वदतु वदतु। आंजनेयः माने अंजनी का पुत्र है। आंजनेय माने हनुमान। हनुमान है, उनको आंजनेय भी कहा जाता है क्योंकि वो अंजनी का पुत्र है, इसीलिए। मतलब ये उनका निकनेम है, आंजनेय निकनेम है उनका। निकनेम नहीं होता, ये निकनेम नहीं होता, नामांतर, दूसरा नाम। ओके ओके ठीक है, ये दूसरा नाम है। आंजनेयः, पवनसुतः, हनुमान एवं बहुभः सन्ति। तर्हि अत्र रामः आंजनेयस्य कृते अंगुलीयकं ददाति। जैसे अहं वदामि, षष्ठी विभक्ति भवति। यथा प्रकाश महोदय अस्ति, अहं वदामि, प्रकाश महोदय अहं भवतः कृते पुस्तकं ददामि। अहं भवतः कृते पुस्तकं ददामि, स्वीकरोतु। एवं कर्णः ब्राह्मणस्य कृते कवचं ददाति। कर्णः ब्राह्मणस्य कृते कवचं ददाति। जानाति वा? एषा कथा अस्ति, सम्यक् अस्ति। परं वदामि। तर्हि कर्णः कस्य कृते कवचं ददाति? कर्णः ब्राह्मणस्य कृते कवचं ददाति। एषः ब्राह्मणः वस्तुतः इन्द्रः अस्ति। इन्द्रः ब्राह्मण रूपं धृत्वा गतवान्। तर्हि कर्णः ब्राह्मणस्य कृते कवचं ददाति, है ना? सम्यक् अस्ति। अग्रे नयतु प्रकाश जी। प्रत्यय के लिए क्या हिंदी यूज करेंगे? प्रत्यय के लिए हिंदी क्या यूज करेंगे? जैसे कर्ण ब्राह्मण के लिए कवच दान कर रहा है, कवच दे रहा है। के लिए लिख सकते हैं प्रत्यय का। हाँ एग्जैक्टली। हाँ के लिए। हाँ थैंक यू सर। हाँ स्वागतम। अत्र पश्यतु अग्रे। रमेशः गोपालः मधुरं ददाति। गुरुजी कृत्य की जगह ऐसा नहीं बोल सकते? ब्राह्मणार्थम, ब्राह्मण के लिए। ब्राह्मणार्थम, ऐसा भी बोल सकते हैं, लेकिन ये थोड़ा सा वैसा भी बोल सकते हैं। ब्राह्मण के लिए ब्राह्मणार्थम, चलिष्यति, वैसा भी चल सकता है। लेकिन ब्राह्मण के लिए यहाँ थोड़ा वो अलग वाला भाव आ रहा है। असल में ये दूसरी विभक्ति का प्रयोग है, लेकिन हम लोग उसको संक्षेप प्राथमिक स्टेज में उसको छोड़ रहे हैं, नहीं तो चतुर्थी से काम चलता है ये वाला। ठीक है। अग्रे गच्छामः। जैसे गुरुजी इसमें षष्ठी विभक्ति में या अंजनेय बोला आपने, अंजनेय या नहीं आएगा? आंजनेयस्य बोला मैंने। आंजनेयस्य। असल में उनका नाम है आंजनेयः। आंजनेयः उनका नाम है, तो उनको आंजनेयस्य। जैसे रामः रामस्य, श्यामः श्यामस्य, कुबेरः कुबेरस्य एवं। ठीक है। अग्रे वयम् उदाहरणं वदामः। पश्यतु, रमेशः गोपालः मधुरं ददाति। ऐसा क्या है, किमस्ति? अस्तव्यस्तमस्ति। वयं सेंटेंस निर्माणं कुर्मः। कथं? रमेशः गोपालस्य कृते मधुरं ददाति। रमेशः गोपालस्य कृते मधुरं ददाति। रमेशः शिक्षकस्य कृते सुधाखण्डं ददाति। रमेशः वैद्यस्य कृते धनं ददाति। एवं अग्रे प्रकाश महोदय वदति।
रमेशः सुरेशस्य कृते किं ददाति? आम्, रमेशः सुरेशस्य कृते आभरणं ददाति। वेङ्कट महोदयः वेङ्कट महोदय अग्रे वेङ्कट महोदय वदति। रमेशः सुनीलस्य कृते किं ददाति? रमेशः सुरेशस्य कृते आभरणं ददाति। अग्रिमं सुनीलस्य कृते कन्दुकं ददाति। समीचीनम्। रमेशः सुनीलस्य कृते कन्दुकं ददाति। सुनीलस्य कृते कन्दुकं ददाति। आनन्द महोदयः रमेशः प्रशान्तस्य कृते किं ददाति? रमेशः प्रशान्तस्य कृते पुस्तकं ददाति। अच्छा, उपनेत्रम् अस्ति अत्र। हाँ, पुस्तकं ददाति। सम्यक् सम्यक्। हाँ हाँ, एवमेव अहं यदि भवति कर्ता तर्हि कथं भवति? अहं गोपालस्य कृते मधुरं ददामि। गोपालस्य कृते मधुरं ददामि। अहं शिक्षकस्य कृते सुधाखण्डं ददामि। अहं वैद्यस्य कृते धनं ददामि। हाँ हाँ, कश्चित् अन्यः वक्तुम् इच्छति चेत् वदतु। ठीक अर्थ कृते का ठीक अर्थ क्या है? क्या किम? कृते का ठीक अर्थ क्या है? कृते का कर्ता कौन है? न जानामि। पश्यतु, कृते का कर्ता, कृते ये क्रियापद नहीं है महोदय। कृते जो है ये क्रियापद नहीं है, ये अव्यय है। संभाषण संदेशस्य कृते संस्कृतेन हाँ, फॉर हिम, फॉर सुरेश, फॉर गोपाल, फॉर शिक्षक। हाँ, एवम् अस्ति। ठीक है, सम्यक् सम्यक्। हाँ, अस्तु अस्तु। हाँ हाँ, अधुना महोदय भवान् एव अग्रे उदाहरणं वदति। अहं वैद्यस्य कृते धनं ददामि। एतस्य अग्रे वदतु। अहं सुरेशस्य कृते आभरणं ददामि। हाँ हाँ, कोई अन्यः वदतु, कोई दूसरा कोई। अहं सुनीलस्य कृते कन्दुकं ददामि। अहं सुनीलस्य कृते कन्दुकं ददामि। कन्दुकं माने बॉल। हाँ, अग्रे कोई इतोपि अन्यः वदति। अहं ज्ञानस्य कृते संस्कृतं पठामि। हाँ, उत्तमम् उत्तमम् उत्तमम्। हाँ अहं प्रशान्तस्य कृते उपनेत्रं ददामि। समीचीनं। प्रशान्तस्य कृते उपनेत्रं ददामि। हाँ, समीचीनम्। अहं जनन्याः कृते शाटिकां ददामि। अहं जनकस्य कृते वस्त्रं ददामि। अहं किम् आञ्जने अथवा गणेशस्य कृते मोदकं ददामि। अहं गणेशस्य कृते मोदकं ददामि। हाँ हाँ हाँ, वदतु। अहं मन्दिरस्य कृते अर्घ्यं ददामि। अच्छा, मंदिरस्य कृते अर्घ्यं न, देवस्य कृते। हाँ, देवस्य कृते अर्घ्यं ददामि। देवस्य कृते अर्घ्यं ददामि। समीचीनं। हाँ हाँ, कोई और ऐसे स्वतंत्र उदाहरण बोलना चाहे तो बोल सकते हैं। अहं मातायाः कृते जलं ददामि। जनन्याः कृते, जनन्याः। अत्र माता तर्हि मातुः कृते। हाँ, पश्यतु किमस्ति। आरम्भदशायां वयं सरलशब्दानां प्रयोगं कुर्मः। वयम् अधुना आरम्भ क्लास 1 मध्ये। गुरुजी, मैं बोलना चाहता हूँ। हाँ हाँ, वदतु। अहं पित्रार्थे औषधयाम् आनयामि। अहं जनकस्य कृते पित्रार्थे औषधाय आनयामि। औषधम आनयामि। अहं पित्रार्थम औषधम आनयामि ऐसा कह सकते हैं, नहीं तो अहम जनकस्य कृते औषधम आनयामि। अच्छा गुरुजी, बहुत बहुत धन्यवाद, अति सुंदर। ठीक, जनकस्य। हाँ, अहम जनकस्य कृते औषधम आनयामि। धन्यवाद गुरुजी, धन्यवाद। जी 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 जी। अहम भिक्षुकस्य कृते भोजनं ददामि। अरे बहु समीचीनं, बहु उत्तमम्। अहम् एकां निमेष समय समाप्तः, अतः केवलम् एका लघु क्रीडां कारयामि। निमेषद्वयं क्रीडायां कृते प्रयोगः करणीयः। माता
मम कृते किं किं ददाति कृपया सर्वे एक वाक्यं वदन्ति शीघ्रं केवल निमेषद्वयम् अहम् अग्रे वदामि। वदतु। माता मम कृते रसगोलकं ददाति। द्वितीयं चुम्की वदति। शीघ्रं शीघ्रं अहं नाम वदामि, त्वरितं वदतु। शीघ्रम् अग्रे अग्रे आनन्द वदतु। इदानीं समय न मिलति, यथा शीघ्रं क्रीडा अस्ति। शीघ्रं वक्तव्यम्। आनन्द माता मम कृते क्षीरं ददाति। अविरल वदतु। पुनः एचपी महोदय वदति। अविरल वदतु। अम्बा मम कृते क्षीरं ददाति। माता मम कृते स्नेहं ददाति। अविरल यादव वदतु। पुनः लक्ष्मण महोदय वदिष्यति। शीघ्रं। अविरल जी न शृणोति। लक्ष्मण महोदय वदतु। अम्बा मम कृते अम्बा मम कृते क्षीरं ददाति। सर्वे क्षीरमेव ददाति। अन्यत् क्षीर को छोड़ करके कुछ और भी बोलना है। भिन्न वाक्यं वदतु। क्रीडा अस्ति। शीघ्रं। मृदुला तिवारी। पुनः राघव प्रकाश महोदय। माता मम कृते भोजनं ददाति। भोजने किं ददाति वदतु। रोटिकां ददाति, शाकं ददाति। राघव प्रकाश महोदय वदतु। पुनः वेंकट नारायण महोदय वदिष्यति। माता मम कृते स्वादिष्ट भोजनं ददाति। आइसक्रीम ददाति वा। वेंकट नारायण महोदय वदतु। माता मम कृते जीवन ददाति। जीवनं ददाति। मीशं जी वदतु। पुनः अभिनव महोदय वदति। शीघ्रं। माता मम कृते मधुर बातें वदति। मधुर वाक्यानि ददाति। वदति। ज्योति पुनः वदति। अग्रे अग्रे पुनः नंदिनी। झटिति वक्तव्यं। नंदिनी ज्योति वदतु। माता मम कृते चायं ददाति। सम्यक्। नंदिनी वदतु। पुनः सारिका। माता इदानीं चायं ददाति। सम्यक् सम्यक् सम्यक्। सारिका भगिनी वदतु शीघ्रम्। अनन्तरं शाल्वी सिंह। पुत्रं मम कृते चरणं स्पर्शयामि। अरे सम्यक्। भवती पुत्रस्य कृते आशीर्वादं ददातु। सुनिंदा मेहता महोदय। सुनिधि मेहता महोदय वदतु। चलो एक अन्तिमं। माता मम कृते कारवेल्लं ददाति। साधु। प्रलय महोदय समयः समाप्तः। मम जनकस्य कृते भोजनं पचामि। सम्यक्। माता मम कृते बूंदी ददाति। उत्तमम्। भोजन पकाने के लिए क्या लिखते हैं संस्कृत में? भोजन पकाने के लिए संस्कृत में क्या लिखते हैं? भोजनं पचति। भोजनं पचति। प्रलय महोदय एकवारं भवान् भोज्य वस्तूनां नामानि वदतु। 10-15 अहं संस्कृतेन वदामि कृपया शीघ्रम्। अच्छा नहीं अच्छा पराठा पराठा पराठा। सर्वे कृपया शृण्वन्तु। घृतचौरी। अग्रे उच्यते प्ररोटिका। पापड़ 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 पापड़। पर्पटः। राइस राइस राइस। राइस ओदनम्। अन्नम् ओदनं तण्डुलः। अग्रे बिस्किट बिस्किट। टाइप न शक्यते, समयः नास्ति। अग्रे टाइप भवती टाइप कृत्वा प्रेषयतु समूहे। बिस्किट बिस्किट बिस्किट। बिस्किट सुपिष्टकम्। आइसक्रीम आइसक्रीम। पयोहिमम्। चॉकलेट चॉकलेट चॉकलेट। चाकलेहः चाकलेहः। दाल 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 दाल। शीघ्रं। दाल दाल दाल। सूपः। जलेबी जलेबी जलेबी। कुण्डलिका। इदानीम् एक शब्दं वदन्तु, अहम् उत्तरं ददामि शीघ्रं। समयः समाप्तः। समयः समाप्तः अस्ति। अस्तु तर्हि शान्तिमन्त्रं वदामः। श्वः वयम् एकवारं भोज्यवस्तूनां नामानि विचिन्त्य आगच्छामः।
वयं संस्कृतेन तेषां नामानि वदामः। अस्तु अस्तु। शान्तिमन्त्रम्। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। शुभरात्रिः। धन्यवाद गुरुजी। शुभरात्रि। पुनर्मिलामः। पुनर्मिलामः। सम्यक्। वयं निश्चयेन मिलामः। अवश्यं मिलामः। अस्तु अस्तु अस्तु।